मल्लारीं जगन्नाथं त्रिपुरारीं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम्। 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 मल्लारीं जगन्नाथं त्रिपुरारीं जगद्गुरुं
मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतं
मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् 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 मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं
मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम् मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं माळसाकान्तं वन्देऽहं कुलदैवतम्।